ओम नमो भगवते वासुदेवाय। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्मकृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यभृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषविचक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुगाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तां सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिल श्रुतिसारमेकमध्यात्मदीपि दीपम् अतितितीर्षदां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्यासमुसूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुर असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। भूतेर्महद्भिर्य इमा पुरो विभुः निर्मायशेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं गृहीष्ट भगवान् वजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। अथ षष्ठोऽध्यायः। राजोवाच न नूनं भगव आत्मा रामाणां योगसमीरितज्ञानावभर्जित कर्मबीजानाम् ऐश्वर्याणि पुनः क्लेशदानि भवितुमर्हन्ति यदृच्छयोपगतानि। ऋषिरुवाच सत्यमुक्तं किन्त्विह वा एकेन मनसोधा विश्रम्भमनवस्थानस्य शठरिकिरात इव सङ्गच्छन्ते तदा चोक्तम् न कुर्यात् कर्हिचित्सख्यं मनसि ह्यनवस्थिते यद्विश्रम्भाचिराचीर्णं च स्कन्दत्तव ऐश्वरम् नित्यं ददाति कामस्य छिद्रं तमनुयेर नेरयः योगिनः कृतमैत्रस्य पत्युर्जायेव पुञ्जली कामो मन्युर्मदो लोभः शोकमोहभयादयः कर्मबन्धश्च यन्मूलः स्वीकुर्यात् को नु तद्बुधः अदैवम् अखिल लोकपाललामोऽपि विलक्षणैर्जडवद् अवधूत वेशभाषा चरितैः अविलक्ष्यति भगवत्प्रभावो योगिनां साम्बराय विधिम् अनुशिक्षयन् स्वकळेबरं जिहासुर आत्मन्यात्मानम् असंव्यहितम् अनर्थान्तरभवेन अन्वीक्षमाण उपरतानुवृत्तिर्उपरपराम तस्य हवा एवं मुक्तलिङ्गस्य भगवत ऋषभस्य योगमाया वासनया देह इमां जगतीम् अभिमानाभासेन संक्रममाणः कोङ्गवेङ्गकुडकान् दक्षिणकर्णाटकान् देशान् यदृच्छयोपगतः कुडकाचलोपवन आस्यकृत अस्मकळवळ उन्माद इव मुक्तमूर्धजो असंवीत एव विचचार अध समीरवेग विदूत वेणुर्विकर्षणजादो ग्रदावानलस्त ध्वनम् आलेलिहानः सह तेन ददाह यस्य किलानुचरितमुपाकर्ण्य कोङ्ग व्यङ्ग कुडकानां राजर्हन्नामोपशिक्ष्य कलावधर्म
उत्कृष्यमाणे भवितव्येन विमोहित स्वधर्मपथम् अकुतोभम् अपहाय कुपतपाखण्डम् अमञ्जसं निजमनीषया मन्द सम्प्रवर्तयिष्यते येन कवावकलौ मनुजापसदा देवमाया मोहिताः स्वविधिनियोगशौच चारित्रविहीना देवकेळनान्यपव्रतानि निज निजेच्छया गृह्णानाः अस्नानाचमन अशौचकेर्लोलुञ्चनादीनि कलिना धर्मबहुलेनोपहत धियो ब्रह्म ब्राह्मण यज्ञ पुरुष लोक विदूषकाः प्रायेण भविष्यन्ति ते च ह्यवाक्तनया निजलोकयात्रयान्त परम्परया आश्वस्तास्तमस्यन्ते स्वयमेव प्रपतिष्यति अयम् अवतारो रजसोपपुप्लद कैवल्योपशिक्षाणार्थः तस्यानुगणान् श्लोकान् गायन्ति अहो भुव सप्तसमुद्रवत्या द्वीपेषु वर्षेष्वधि पुण्यमेतद् गायन्ति यत्र त्यजना मुरारेः कर्माणि भद्राण्यवतारवन्ति अहोऽनुवंशो यशसावदातः प्रयव्रता यत्र पुमान् पुराणः कृतावतार पुरुषस आद्यः चचार धर्मं यत् अकर्म हेतुं कोऽन्वस्य काष्ठाम् अपरोदगच्छेत् मनोरथेनाप्यवस्य योगी यो योगमाया स्पृहयत्युदस्ता यथत्तया येन कृतप्रयत्नाः इति कस्मः सकलवेदलोकदेव ब्राह्मणगवां परमगुरोर्भगवत ऋषभाख्यस्य विशुद्धाचरितमीरितं पुंसां समस्तदुश्चरिताभिहरणं परममहामङ्गलाय नमिदम् अनुश्रद्धयोपचितयानुशृणोत्याश्रावयति वावहितो भगवति तस्मिन् वासुदेव एकान्ततो भक्तिरनरोरपि समनुवर्तते यस्यामेव कवय आत्मानम् अविरतं विविध वृजिन संसार परितापोपदपि अमानम् अनुसवनं स्नापयन्तस्तयैव परया निर्व्यत्य ह्यपवर्गम् आत्यन्तिकं परमपुरुषार्थम् अभि स्वयम् आसादितं नो एवाद्रियन्ते भगवदीयत्वेनैव परिसमाप्त सर्वार्थः राजन्पतिर्गुलरं भवतां यदूनां दैवं प्रियः कुलपति क्व च किङ्करो वः अस्त्वेवमङ्ग भगवान् भजतां मुकुन्दो मुक्तिं ददाति कर्हिचित् स्मन भक्तियोगं नित्यानुभूत निजलाभ निवृत्त तृष्णः श्रेयस्य दद्रच्चनलात् चिरस्पुप्तभक्तेः लोकस्य यः करुणया अभयात्मलोकम् आख्यां नमो भगवते ऋषभाय तस्मै इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ऋषभदेवानुचरिते षष्ठोऽध्यायः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द। थैंक यू।